श्री जानकी स्तोत्रम् नीलनीरजदयादलायते क्षणां लक्ष्मणाग्रज भुजावलम्बिनीं शुद्धिमिद्दहने प्रतित्सतीं भावये मनसि रामवल्लभां रामपादविनिवेशिते क्षणामंग कान्तिपरिभूतहाटकां ताटकारी परुषोक्ति विक्लवां भावये मनसि रामवल्लभां कुन्तलाकुलकपोलमाननं राहुवक्त्रग सुधाकरद्युतिं वाशसाप्तिदधतीं हियाकुलां भावये मनसि रामवल्लभां कायावाङ्मनसङ्गं यदि वधां स्वप्नजागृतिसुराघवेतरं तद्दहाङ्गमिति पावकं यतीं भावये मनसि रामवल्लभाम् इन्द्ररुद्रधनदाम्बुपालकैः सद्विमानगणमस्थितैर्दिवि पुष्पवर्षमनु संस्तुताङ्घ्रिकां भावये मनसि रामवल्लभाम् सञ्चयैर्विशदां विमानगैर्विस्मयाकुलमनोभिवीक्षितां तेजसां पिदधतीं सदा दिशो भावये मनसि रामवल्लभाम् इति श्री जानकी स्तोत्रम् सम्पूर्णम्। ॐ श्री जानकी स्तोत्रम् नीलनीरजदयादलायते क्षणां लक्ष्मणाग्रज भुजावलम्बिनीं शुद्धिमिद्दहने प्रतित्सतीं भावये मनसि रामवल्लभां रामपादविनिवेशिते क्षणामंग कान्तिपरिभूतहाटकां ताटकारी परुषोक्ति विक्लवां भावये मनसि रामवल्लभां कुन्तलाकुलकपोलमाननं राहुवक्त्रग सुधाकरद्युतिं वाशसाप्तिदधतीं हियाकुलां भावये मनसि रामवल्लभां कायावाङ्मनसङ्गं यदि वधां स्वप्नजागृतिसुराघवेतरं तद्दहाङ्गमिति पावकं यतीं भावये मनसि रामवल्लभाम् इन्द्ररुद्रधनदाम्बुपालकैः सद्विमानगणमस्थितैर्दिवि पुष्पवर्षमनु संस्तुताङ्घ्रिकां भावये मनसि रामवल्लभाम् सञ्चयैर्विशदां विमानगैर्विस्मयाकुलमनोभिवीक्षितां तेजसां पिदधतीं सदा दिशो भावये मनसि रामवल्लभाम् इति श्री जानकी स्तोत्रम् सम्पूर्णम्। ॐ श्री जानकी स्तोत्रम् नीलनीरजदयादलायते क्षणां लक्ष्मणाग्रज भुजावलम्बिनीं शुद्धिमिद्दहने प्रतित्सतीं भावये मनसि रामवल्लभां रामपादविनिवेशिते क्षणामंग कान्तिपरिभूतहाटकां ताटकारी परुषोक्ति विक्लवां भावये मनसि रामवल्लभां कुन्तलाकुलकपोलमाननं राहुवक्त्रग सुधाकरद्युतिं वाशसाप्तिदधतीं हियाकुलां भावये मनसि रामवल्लभां कायावाङ्मनसङ्गं यदि वधां स्वप्नजागृतिसुराघवेतरं तद्दहाङ्गमिति पावकं यतीं
भावये मनसि रामवल्लभाम् इन्द्ररुद्रधनदाम्बुपालकैः सद्विमानगणमस्थितैर्दिवि पुष्पवर्षमनु संस्तुताङ्घ्रिकां भावये मनसि रामवल्लभाम् सञ्चयैर्विशदां विमानगैर्विस्मयाकुलमनोभिवीक्षितां तेजसां पिदधतीं सदा दिशो भावये मनसि रामवल्लभाम् इति श्री जानकी स्तोत्रम संपूर्णम्। ओम श्री जानकी स्तोत्रम। नीलनीरजदया दलायते क्षणां लक्ष्मणाग्रज भुजावलम्बिनीं शुद्धिमिद्दहने प्रतित्सतीं भावये मनसि रामवल्लभाम् रामपादविनिवेशिते क्षणामङ्ग कान्तिपरिभूतहाटकां ताटकारी परुषोक्ति विक्लवां भावये मनसि रामवल्लभाम् कुन्तलाकुलकपोलमाननं राहुवक्त्रग सुधाकरद्युतिं वाशसाप्तिदधतीं हियाकुलां भावये मनसि रामवल्लभाम् कायावाङ्मनसङ्गं यदि वधां स्वप्नजागृतिसुराघवेतरं तद्दहाङ्गमिति पावकं यतीं भावये मनसि रामवल्लभाम् इन्द्ररुद्रधनदाम्बुपालकैः सद्विमानगणमस्थितैर्दिवि पुष्पवर्षमनु संस्तुताङ्घ्रिकां भावये मनसि रामवल्लभाम् सञ्चयैर्विशदां विमानगैर्विस्मयाकुलमनोभिवीक्षितां तेजसां पिदधतीं सदा दिशो भावये मनसि रामवल्लभाम् इति श्री जानकी स्तोत्रम संपूर्णम्। ओम श्री जानकी स्तोत्रम। नीलनीरजदया दलायते क्षणां लक्ष्मणाग्रज भुजावलम्बिनीं शुद्धिमिद्दहने प्रतित्सतीं भावये मनसि रामवल्लभाम् रामपादविनिवेशिते क्षणामङ्ग कान्तिपरिभूतहाटकां ताटकारी परुषोक्ति विक्लवां भावये मनसि रामवल्लभाम् कुन्तलाकुलकपोलमाननं राहुवक्त्रग सुधाकरद्युतिं वाशसाप्तिदधतीं हियाकुलां भावये मनसि रामवल्लभाम् कायावाङ्मनसङ्गं यदि वधां स्वप्नजागृतिसुराघवेतरं तद्दहाङ्गमिति पावकं यतीं भावये मनसि रामवल्लभाम् इन्द्ररुद्रधनदाम्बुपालकैः सद्विमानगणमस्थितैर्दिवि पुष्पवर्षमनु संस्तुताङ्घ्रिकां भावये मनसि रामवल्लभाम् सञ्चयैर्विशदां विमानगैर्विस्मयाकुलमनोभिवीक्षितां तेजसां पिदधतीं सदा दिशो भावये मनसि रामवल्लभाम् इति श्री जानकी स्तोत्रम संपूर्णम्। ओम श्री जानकी स्तोत्रम। नीलनीरजदया दलायते क्षणां लक्ष्मणाग्रज भुजावलम्बिनीं शुद्धिमिद्दहने प्रतित्सतीं
भावये मनसि रामवल्लभां रामपादविनिवेशिते क्षणामङ्ग कान्तिपरिभूतहाटकां ताटकारी परुषोक्ति विक्लवां भावये मनसि रामवल्लभां कुन्तलाकुलकपोलमाननं राहुवक्त्रग सुधाकरद्युतिं वाशसाप्तिदधतीं हियाकुलां भावये मनसि रामवल्लभां कायावाङ्मनसङ्गं यदि वधां स्वप्नजागृतिसुराघवेतरं तद्दहाङ्गमिति पावकं यतीं भावये मनसि रामवल्लभाम् इन्द्ररुद्रधनदाम्बुपालकैः सद्विमानगणमस्थितैर्दिवि पुष्पवर्षमनु संस्तुताङ्घ्रिकां भावये मनसि रामवल्लभाम् सञ्चयैर्विशदां विमानगैर्विस्मयाकुलमनोभिवीक्षितां तेजसां पिदधतीं सदा दिशो भावये मनसि रामवल्लभाम् इति श्री जानकी स्तोत्रं सम्पूर्णम्। ॐ श्री जानकी स्तोत्रम् नीलनीरजदयादलायते क्षणां लक्ष्मणाग्रज भुजावलम्बिनीं शुद्धिमिद्दहने प्रतित्सतीं भावये मनसि रामवल्लभां रामपादविनिवेशिते क्षणामङ्ग कान्तिपरिभूतहाटकां ताटकारी परुषोक्ति विक्लवां भावये मनसि रामवल्लभां कुन्तलाकुलकपोलमाननं राहुवक्त्रग सुधाकरद्युतिं वाशसाप्तिदधतीं हियाकुलां भावये मनसि रामवल्लभां कायावाङ्मनसङ्गं यदि वधां स्वप्नजागृतिसुराघवेतरं तद्दहाङ्गमिति पावकं यतीं भावये मनसि रामवल्लभाम् इन्द्ररुद्रधनदाम्बुपालकैः सद्विमानगणमस्थितैर्दिवि पुष्पवर्षमनु संस्तुताङ्घ्रिकां भावये मनसि रामवल्लभाम् सञ्चयैर्विशदां विमानगैर्विस्मयाकुलमनोभिवीक्षितां तेजसां पिदधतीं सदा दिशो भावये मनसि रामवल्लभाम् इति श्री जानकी स्तोत्रं सम्पूर्णम्। ॐ श्री जानकी स्तोत्रम् नीलनीरजदयादलायते क्षणां लक्ष्मणाग्रज भुजावलम्बिनीं शुद्धिमिद्दहने प्रतित्सतीं भावये मनसि रामवल्लभां रामपादविनिवेशिते क्षणामङ्ग कान्तिपरिभूतहाटकां ताटकारी परुषोक्ति विक्लवां भावये मनसि रामवल्लभां कुन्तलाकुलकपोलमाननं राहुवक्त्रग सुधाकरद्युतिं वाशसाप्तिदधतीं हियाकुलां भावये मनसि रामवल्लभाम् कायावाङ्मनसङ्गं यदि वधां स्वप्नजागृतिसुराघवेतरं तद्दहाङ्गमिति पावकं यतीं भावये मनसि रामवल्लभाम् इन्द्ररुद्रधनदाम्बुपालकैः सद्विमानगणमस्थितैर्दिवि पुष्पवर्षमनु संस्तुताङ्घ्रिकां भावये मनसि रामवल्लभाम्
सञ्चयैर्हृदि विशदां विमानगैर्विस्मयाकुलमनोभिवीक्षितां तेजसां पिदधतीं सदा दिशो भावये मनसि रामवल्लभाम्। इति श्री जानकी स्तोत्रम संपूर्णम्।